विद्यालयस्य सभागारः मञ्जे विद्यालयस्य प्रधानाचार्यः, प्रदेशस्य पर्यटनाधिकारी, केचित् अध्यापकाः च उपविष्टाः सन्ति। अभिनन्दनं भवताम् अस्मिन् प्रदेशे। प्रसीदामि यत् भवन्तः अस्य रम्यस्य प्रदेशस्य विषये ज्ञातुम् अति उत्सुकः। एतदर्थं स्थलानां दर्शनाय प्रबन्धः अपि वर्तते, परन्तु सम्प्रति प्रश्नोत्तरमाध्यमेन भवतां जिज्ञासां शमयितुम् इच्छामि। प्रथमं तु अहम् एव एकं प्रश्नं पृच्छामि। अस्य प्रदेशस्य नाम अरुणाचलः कथं जातम् अनुमीयताम्? अहं चिन्तयामि यत् अरुणः तु सूर्यस्य पर्यायः। अस्य प्रकाशः सर्वप्रथमम् इमं प्रदेशं स्पृशति, अतः अरुणस्य प्रदेशः अरुणाचलः। शोभनम्, उचितमुक्तम्। हिमाद्रितुङ्गशृङ्गैः सुशोभिता सूर्योदयभूमिः इयम्, अतः अरुणाचलः। अस्मिन् प्रदेशे 50 अधिकाः नद्यः प्रवहन्ति। विपुला च अत्र वनसम्पदा। वनौषधीनां तु अयं स्रोतः एव। पुष्पाणां समृद्धिः, सुगन्धिः च मनोहरः। सर्वत्र हरितिमा। शुद्धपर्यावरणेन युक्तस्य अस्य प्रदेशस्य केवलं प्रकृतिः एव न विविधा, मनोहरा च, प्रत्युत संस्कृतिः अपि। अस्य प्रदेशस्य राजधानी का? ईटानगरम् अस्य प्रदेशस्य राजधानी। अत्रत्य जनजातीनां कानि प्रमुखानि आजीविकासाधनानि? कृषिः, शिल्पकला, वनसम्पत् चैव एतेषां प्रमुखानि आजीविकासाधनानि। अस्य प्रदेशस्य प्रमुखाः उत्सवाः के? साधु पृष्टम्। अत्र अनेके प्रमुखोत्सवाः। वाङ्चो जनजातीनां प्रमुखपर्व ओरिया इति अस्ति। एतत्तु फर्वरी इति मासे मान्यते। अस्मिन् अवसरे कृषिभूमिपूजनं, सेतुनिर्माणं च सामाजिकं कार्यं क्रियते। मोपीन् इति अपि कृषिपर्व अस्ति। देवानाम् अपि देवः मोपीन् इति कथ्यते। होळी सदृशम् एव पर्व इदं। जनाः परस्परं मुखे, कपोले च शालिचूर्णं लिम्पन्ति। इदम् एप्रिल् इति मासे मान्यते। ओणं पर्व समं साडकेन् एकम् अन्यत् पर्व अस्ति। लामा सम्प्रदायस्य लोसर् इति प्रमुखं पर्व अपि फर्वरी इति मासे सम्पद्यते। अस्माभिः मिथुन इति विषये अपि किञ्चित् श्रुतं। किं तत्? मिथुनः गोमहिषसदृशः एकः विशिष्टः राजपशुः अस्ति। वयम् अत्रत्यानाम् ऐतिहासिकस्थलानां विषये ज्ञातुम् इच्छामः। मया पूर्वमेव उक्तं यद् अस्य प्रदेशस्य दर्शनीयस्थलानां दर्शनाय विशेषः प्रबन्धः अपि अस्ति। अधुना तु वयम् अनेन प्रक्षेपकयन्त्रेण केषाञ्चित् स्थलानां परिचयं प्राप्स्यामः। पश्यत एतत् चित्रं। किम् एतत्? कस्यचित् दुर्गस्य चित्रम्? आम्, एतत् दिवाङ्ग उपत्यकामण्डले स्थितं भीष्मकनगरदुर्गम्। अस्य अवशेषाः तु आर्यकलासंस्कृतिसम्बन्धः परिचायकाः। अधुना इदं चित्रं पश्यताम्। अहं जानामि, इदं तु तवाङ्गगोम्पा इति प्रसिद्धः बौद्धमठः। सम्यक् अभिज्ञातम्। मनोहरे सुरम्ये तवाङ्ग इति स्थले राजते अयं बौद्धमठः। 500 बौद्धभिक्षूणां निवासयोग्या स्थली इयम्। लोहितजनपदे अपि अनेक बौद्धविहाराः सन्ति। मान्यवर, मया अस्य प्रदेशस्य परशुरामकुण्डम् इति दर्शनीयस्थलविषये अपि पठितं। किम् इदम्? आम्, एतत् कुण्डं तु लोहितनद्याः किञ्चित् दूरे अस्ति। पूर्वमिदं ब्रह्मकुण्डमासीत्। इदं लोहितनद्याः उद्गमस्थलम् इति मन्यते। अत्र अनेकानि अन्यानि दर्शनीयानि स्थलानि अपि सन्ति। अस्माकं पर्यटनविभागेन प्रकाशितां केषाञ्चित् प्रसिद्धस्थलानां सूची पठित्वा ज्ञायताम् इमानि पर्यटनस्थलानि। अधुना तु वयम् एतानि स्थलानि द्रष्टुम् उत्सुकाः स्मः। शोभनम्। एतेषां दर्शनाय सम्पूर्णव्यवस्था वर्तते। कार्यक्रमस्तु सुनिश्चितः। जलपानाद् अनन्तरं वयं सर्वे गमिष्यामः।